नमस्काराः सुहृदः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे अद्य ऊनचत्वारिंशदधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे ऊर्णुय आच्छादने इति धातोः लटि लकारे रूपाणि साधयित्वा प्रदर्शितानि। ततः लिटि लकारे प्रथम पुरुषैकवचने ऊर्णुनाव इति रूपमपि साधितं, प्रक्रिया प्रदर्शिता। तत्र रूपसाधनिकाक्रमे ग्रन्थे पंक्तिरुल्लिखिता अस्ति। यस्याः पंक्तेः व्याख्यानं प्रारब्धमेवासीत्, पंक्तिः व्याख्यायमानैवासीत्, परं समयस्य बाध्यतया व्याख्या संपूर्णतां न याता। मध्ये एव पाठविरामः कर्तव्यः संजातः। अतः पंक्तेः आशयः अद्य पाठेऽस्मिन् वितन्यते। ऊर्णु धातोः लिटि लकारे प्रथम पुरुषैकवचने किं रूपं साधितम्? ऊर्णुनाव। तत्र प्रश्नः संजायते यत् ऊर्णु धातोः लिटि लिटः स्थाने तिपि तिपः स्थाने णलि, ऊर्णु अ इत्यत्र धातोर्द्वित्वे प्राप्ते एकाचो द्वे प्रथमस्य इत्यनेन धातोः अजादित्वात् द्वितीयस्य एकाचः द्वित्वे कर्तव्ये नन्द्राः संयोगादयः इति सूत्रेण संयोगादेः रेफस्य द्वित्वनिषेधे एकाच् कः अवशिष्टः? णु। णु शब्दः, तस्य द्वित्वं स्यात्। णु शब्दस्य द्वित्वे कृते रूपं कीदृशं भवेत्? ऊर्णुडाव। परन्तु साधितं रूपं किम्? ऊर्णुनाव। तत् कथम्? अयं प्रश्नः अस्ति। प्रश्नं मनसि निधाय ग्रन्थकृता समाहितं पंक्तिर्लिखिता नु शब्दस्य द्वित्वम् अणत्वस्य असिद्धत्वात्। अस्याः पंक्तेः अयम् आशयः यत् ऊर्णु धातौ उपदेशे णकारो नास्ति। उपदेशे अस्ति नकारः ऊर्णु। तस्य नकारस्य रसाभ्यां नोणः समानपदे इत्यनेन रेफात् परस्य नकारस्य णत्वं जातम्। णत्वे कृते ऊर्णु इति धातुः अस्ति। लिटि लकारे धातोर्द्वित्वे कर्तव्ये द्वितीयस्य एकाचः द्वित्वं विधातव्यं। स द्वितीयः एकाच् कः? नु इति शब्दः, यस्य द्वित्वं विधातव्यं। नु शब्दस्य द्वित्वं भवति, न तु णु शब्दस्य। कथं? तरसाभ्यां नोणः समानपदे इति सूत्रेण यन्नत्वं विहितं तत् णत्वं द्वित्वविधिं प्रति असिद्धम् अस्ति, पूर्वत्रा सिद्धम् इति सूत्रेण। यतोहि द्वित्वम् अस्ति सपादसप्ताध्यायीस्थं षष्ठं, षष्ठाध्याये द्वित्वप्रकरणम् अस्ति। णत्वम् अस्ति आष्टमिकम्, अष्टमाध्यायस्य चतुर्थपादे कथितं। त्रिपादित्वात् णत्वं सपादसप्ताध्यायीस्थे द्वित्वे कर्तव्ये
असिद्धं भवति। णत्वस्य असिद्धतया द्वित्व विधायक शास्त्र दृष्टौ तत्र नु शब्दः वर्तते। अवगतम्? अतः नु शब्दस्य द्वित्वम् इति लिखितं ग्रन्थे। नु शब्दस्य द्वित्वे कृते ऊर्नु नु अ उत्तरखण्डे अणलि परे उकारस्य वृद्धौ औकारे आवादेशे ऊर् नु नाव इत्यत्र अभ्यासे यः नकारः तस्य पुनः रेफात् परत्वात् णत्वं भवति। रसाभ्यां नोणः समानपदे तेन अभ्यासे णकारः श्रूयते, अभ्यासात् परः यः उत्तरखण्डः तत्र नकार एव श्रूयते। अतः ऊर्णुवाव इत्येव रूपं सिद्ध्यति। इदं समाधानं जातं नु शब्दस्य द्वित्वं णत्वस्य असिद्धत्वात्। अस्याः पङ्क्तेः आशयः स्पष्टः सञ्जातः। इदानीं पुनः प्रश्नो भवति, किं पूर्वत्रासिद्धम् इति सूत्रेण यत् सपादसप्त्याध्यायीस्थं प्रति त्रिपादीस्थम् असिद्धं भवति शास्त्रं, तत्र असिद्धत्वनिषेधकं वचनम् अस्ति। किं पूर्वत्रासिद्धीयमद्विर्वचने इयं परिभाषा वर्तते। अस्याः परिभाषायाः अर्थः कः? द्विर्वचने कार्ये कर्तव्ये पूर्वत्रासिद्धीयम् असिद्धत्वं न प्रवर्तते। त्रिपादीस्थम् अपि कार्यं द्विर्वचनं प्रति असिद्धं न भवति। अनया परिभाषया त्रिपादीस्थं यत् कार्यं अणत्वकार्यं तत् द्विर्वचनं प्रति असिद्धं न स्यात्। असिद्धत्वाभावे णु अयमेव शब्दः अस्ति। णु शब्दस्यैव द्वित्वे उभयोरपि खण्डयोः णकारः एव श्रूयेत। अतः ऊर्णुणाव इति एतादृशेनैव रूपेण भाव्यम् इति शङ्का इति प्रश्नः पुनरपि समुत्थितः। तस्याः आशङ्कायाः समाधानं कृतं ग्रन्थकारेण। किं पूर्वत्रासिद्धीयमद्विर्वचने इति तु अनित्यम्। इदं वचनम् इयं परिभाषा अनित्या वर्तते। अतः अनित्यत्वात् अत्र इयं परिभाषा न प्रवर्तते। अतः द्वित्वे कर्तव्ये णत्वम् असिद्धं भवत्येव। अतः नु शब्दस्यैव द्वित्वम्। अत्र प्रमाणं किम्? पूर्वत्रासिद्धीय मद्विर्वचने इति वचनम् अनित्यम् इति परिभाषा अनित्या। अनित्यत्वात् सर्वत्र अस्याः प्रवृत्तिर्न भवति इति कथने किमपि प्रमाणमपि अस्ति? प्रमाणे सति कथनं मन्तव्यं, न तु प्रमाणाभावे। प्रमाणं किं? तत्र परिभाषायाः अनित्यत्वे प्रमाणे जिज्ञासिते सति प्रमाणम् उपन्यस्यते। किं प्रमाणम्? उभौ साभ्यासस्य इति लिङ्गात्। लिङ्गम् अस्ति, ज्ञापकम् अस्ति। किम्? उभौ साभ्यासस्य इति सूत्रम्। कुत्र ज्ञापकम् अस्ति इदं सूत्रम्? पूर्वत्रासिद्धीय मद्विर्वचने इति परिभाषायाः अनित्यत्वे ज्ञापकम् अस्ति। कथम् इदं सूत्रं परिभाषायाः अस्याः अनित्यत्वे ज्ञापकम् इति विचारणीयम्। तत्र उभौ साभ्यासस्य इति सूत्रस्य अर्थः कः इति विचारणीयः। तस्य सूत्रस्य
उदाहरणं किं तत् विचारणीयम्। तस्य उदाहरणस्य सिद्धिः कथं भवति तत् विचारणीयम्। तस्य प्रयोगस्य सिद्ध्यर्थं सूत्रस्य आवश्यकता अस्ति न वा अस्ति इति विचारणीयम्। एवं प्रकारेण विचारे कृते सति स्पष्टो भविष्यति यत् उभौ साभ्यासस्य इति सूत्रं परिभाषायाः अस्याः अनित्यत्वे ज्ञापकम् अस्ति। प्रथमं सूत्रस्य अर्थोपगन्तव्यः। उभौ साभ्यासस्य इत्यस्य अर्थः अस्ति साभ्यासस्य अर्थात् अभ्याससहितस्य अनितेः। अनितेः इति सूत्रम् अनुवृत्तं भवति। अनितेः अर्थात् अनधातोः अनप्राणने इति धातुः अस्ति तस्य धातोः उभौ नकारौ। साभ्यासे एकः नकारः अभ्यासे भविष्यति एकः अभ्यासात् उत्तरखण्डे भविष्यति। तौ उभौ अपि नकारौ णत्वं प्राप्नुतः। उभयोः नकारयोः णत्वं भवति णकारादेशो भवति इति सूत्रस्य अर्थः अस्ति। उपसर्गस्थात् निमित्तात् परस्य साभ्यासस्य अनितेः उभौ नकारौ। एकः नकारः अभ्यासस्थः अपरः नकारः अभ्यासात् उत्तरखण्डस्थः। तौ उभावपि नकारौ णत्वं प्राप्नुतः अर्थात् उभयोः नकारयोः स्थाने णकारादेशौ भवतः। सूत्रस्य अर्थः अवगतः। पूर्वम् अनितेः इति सूत्रमस्ति तेन उपसर्गस्थात् निमित्तात् परस्य अनधातोः नकारस्य णत्वं विधीयते। यथा प्राणिति अनधातोः लटि रूपम् अस्ति अनिति। तत्र प्र इत्युपसर्गयोगे प्र अनिति सवर्णदीर्घे प्राणिति। प्र इति उपसर्गः उपसर्गस्थं निमित्तं रेफः तस्मात् रेफात् परः यः अनधातुः तस्य अनधातोः नकारस्य णकारादेशो भवति। प्राणिति इति रूपं सिद्ध्यति। तस्मात् परः अस्ति उभौ साभ्यासस्य। अस्य सूत्रस्य उदाहरणं किम्? अस्य सूत्रस्य उदाहरणम् अस्ति प्राणिणत्। प्राणिणत् अनप्राणने इति धातोः प्रेरणायाम् अर्थे हेतुमति च इति सूत्रेण णिचि प्रत्यये अनुबन्धलोपे कृते अन इ णिचः णित्वात् अनधातोः उपधायाः वृद्धौ आन इ आनि आनि इति ण्यन्तो धातुर्भवति। तस्मात् ण्यन्तात् धातोः लुङि लकारे प्र इत्युपसर्गपूर्वकात् रूपमस्ति प्राणिनत्। प्र इत्युपसर्गपूर्वकात् आनि इति ण्यन्तात् धातोः लुङि लकारे परस्मैपदे लुङः स्थाने प्रथम पुरुषैकवचने तिवादेशे धातोः अजादित्वात् आडागमे प्र आ आनि अग्रे ति चिलिलुङि इति चिलौ चिलेः स्थाने शजादेशं बाधित्वा णि श्री दृश्रुभ्यः कर्तरि चङ् इति सूत्रेण ण्यन्तात् धातोः परस्य चिलेः चङादेशे अनुबन्धलोपे किं रूपं जातं? प्र आ आनि अ ति। णौ चङ्युपधायाः ह्रस्वः चङ् परेणौ परे उपधायाः ह्रस्वो भवति। आन् इत्यत्र उपधा वर्तते आकारः तस्य चङ् परके णिचि परे ह्रस्वे कृते अन् इति रूपं जायते। रूपं जातं प्र आ अन् इ अ ति। अवगम्यते? इदानीम् अनितेः इति सूत्रेण प्र इति उपसर्गस्थात् निमित्तात् परस्य अनधातोः नकारस्य णत्वम् अपि प्राप्तं। किञ्च चङि इति सूत्रेण धातोर्द्वित्वम् अपि प्राप्तं। धातुः कः अस्ति?
ण्यन्तः अनि धातुः। उभयोः प्राप्तयोः किं कर्तव्यं? तत्र उच्यते पूर्वत्र सिद्धीयतया णत्वस्य असिद्धत्वात् पूर्वं द्वित्वं भवति। कस्य भवति द्वित्वं? धातुः अजादिः अस्ति, अतः एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य। अजादेः धातोः द्वितीयस्य एकाचः द्वित्वं भवति। अनि इत्यत्र द्वितीयः एकाच वर्तते नि, तस्य द्वित्वे कृते रूपं किं जायते? प्र आ अ नि अ ति। आटासः धातुः अकारस्य वृद्धौ प्र आनि नि अति। चङि परे णेः लोपे णेरनिटि प्र आन अ ति प्र आ नि न आ नि। अभ्यासे नि वर्तते, उत्तरखंडे णि लोपे न वर्तते। प्र आ नि न अ ति ते इकार लोपे। प्र शब्दस्य अकारेण सह आकारस्य दीर्घे किं रूपं जातं? प्राणिनत्। प्राणिनत् इति रूपं जातम्। अत्र यदि अनितेः इति सूत्रेण णत्वं क्रियते तर्हि अभ्यासस्थस्यैव नकारस्य णत्वं भवति। प्र इति उपसर्गः, उपसर्गस्थं निमित्तं रेफः, रेफात् परः यः अनधातोः नकारः, तस्य नकारस्य अभ्यासस्थस्य नकारस्य णत्वं भवेत्। उत्तरखण्डस्य तु न भवेत्, अभ्यासेन व्यवधानात्। अतः उभयोः खण्डयोः णत्वविधानार्थं सूत्रम् इदम् अस्ति। उभौ साभ्यासस्य। अत्र साभ्यासः अभ्याससहितः अनधातुः वर्तते, अतः साभ्यासस्य अनितेः उपसर्गस्थात् निमित्तात् परस्य उभयखण्डस्थितस्य उभयनकारस्य णकारादेशो भवति। अभ्यासेपि नकारस्य णकारः, उत्तरखण्डेपि नकारस्य णकारः। णत्वे कृते रूपं सिद्धं प्राणिनत्। प्राणिनत् इति रूपसिद्ध्यर्थं वर्तते उभौ साभ्यासस्य इति सूत्रम्। इदमत्र विचारणीयं किं? प्राणिनत् इति रूपसिद्ध्यर्थम् इदं सूत्रम् आवश्यकं? नहीं, नैव आवश्यकं। कुतो न आवश्यकं? यतोहि यदा धातोर्द्वित्वमपि प्राप्तं, अनितेः इति सूत्रेण णत्वं च प्राप्तम्, उभयम् अपि प्राप्तं, तदा किमुक्तं? यत् णत्वस्य असिद्धत्वात् द्वित्वं भविष्यति पूर्वं, परन्तु न। पूर्वत्र सिद्धीय मद्विर्वचने अनया परिभाषया द्वित्वे कार्ये कर्तव्ये णत्वम् असिद्धं न भविष्यति। अतः पूर्वं णत्वमेव भविष्यति। पूर्वं णत्वे कृते प्र आ अणि अति इति रूपं जातं। तत्र धातोः द्वितीयः एकाच वर्तते णि, अतः णि शब्दस्यैव द्वित्वं भवेत्। णि शब्दस्य द्वित्वे कृते अभ्यासेपि णकारः, उत्तरखण्डेपि णकारः श्रूयेत एव। किमर्थम् इदं सूत्रम्? उभौ साभ्यासस्य इति सूत्रं तु व्यर्थं सञ्जातम्। एतत् सूत्रं विनैव रूपसिद्धिः सञ्जाता। द्वित्वात् प्राक् णत्वे कृते, तदनन्तरं णि शब्दस्य द्वित्वे उभयोः खण्डयोः णकारस्य श्रवणे सिद्धे प्राणिनत् इति रूपसिद्धौ सूत्रमिदम् अचरितार्थम्। किं शास्त्रेऽस्मिन् किमपि व्यर्थमस्ति? न। यद्यद् व्यर्थं प्रतीयते तत्तद् ज्ञापनार्थं भवति। व्यर्थं सज ज्ञापयति। तर्हि उभौ साभ्यासस्य इति
व्यर्थं प्रतीयमानेन सूत्रेण किं ज्ञाप्यते त एतदेव ज्ञाप्यते यत् पूर्वत्रा सिद्धीय मद्विर्वचने इति परिभाषा अनित्या वर्तते। अनित्यत्वात् अस्याः क्वचित् प्रवृत्तिर्न भवति। अतः अस्याः परिभाषायाः अप्रवृत्तौ णत्वम् असिद्धं भवत्येव पूर्वत्रा सिद्धम् इत्यनेन। णत्वस्य असिद्धतया नि शब्दस्यैव द्वित्वं भवति। अतः प्राणिनत् इत्यत्र उभयोः खण्डयोः णत्वविधानार्थं सूत्रम् इदम् आवश्यकम्। एवं च परिभाषायाः अनित्यत्वं ज्ञापयित्वा सूत्रमिदं चरितार्थं जायते। स्वांशे तु चरितार्थं जातं सूत्रं, परन्तु ज्ञापनस्य अस्य फलं किं? ज्ञापनस्य फलेनापि केनापि भवितव्यं। अस्य परिभाषा नित्यत्व ज्ञापनस्य फलं किमस्ति? फलमस्ति इदं ऊर्णु नाव परिभाषायाः अनित्यत्वात् अत्रापि इयं परिभाषा न प्रवर्तते, अपितु पूर्वत्रा सिद्धम् इत्यनेन द्वित्वे कार्ये कर्तव्ये पूर्वं विहितं यत् रसाभ्यां नोनः समानपदे इति णत्वं तत् असिद्धं भवति। अतः णत्वस्य असिद्धत्वात् द्वित्वं कस्य भवति? द्वितीयः एकाचकः भवति नु शब्दः। अतः नु शब्दस्य द्वित्वे कृते ऊर् नु नु अ वृद्धौ आवादेशे ऊर् नु नाव इति रूपं सिद्धं। तत्र ऊर् इत्यत्र यः रेफः, तस्मात् परः यः अभ्यासस्थः नकारः, तस्य नकारस्य तु रसाभ्यां नोनः समानपदे इति णत्वं भवति। परन्तु अभ्यासव्यवधानेन उत्तरखण्डस्य नकारस्य णत्वं न भवति। अतः रूपं सिद्ध्यति ऊर्णु नाव। एवं च पूर्वत्रा सिद्धीय मद्विर्वचने इति तु अनित्यम् उभौ साभ्यासस्य इति लिंगात् ज्ञापकात्। तज्ज्ञापकं कथम् इदं सूत्रम् इत्यपि व्याख्यातं। परिभाषायाः अनित्यत्वेन कथं णत्वस्य असिद्धतया नु शब्दस्यैव द्वित्वं जातम् इत्यपि व्याख्यातम्। अतः ऊर्णुधातोः परस्मैपदे लिटि लकारे प्रथम पुरुषे त्रिष्वपि वचनेषु रूपाणि सिद्धानि। किं कानि रूपाणि तानि? ऊर्णु नाव, ऊर्णु नुवतुः, ऊर्णु नुवुः। अतुषः उषश्च कित्वात् तयोः परतः न गुणो भवति नापि वृद्धेः प्रसंगः, अपितु उकारस्य उभङ्गादेशो भवति। विरामः कर्तव्यः भवतु। लिट् लकारस्य अन्यान्यपि रूपाणि साध्यन्ते, तदनन्तरं विरामो भविष्यति। मध्यम पुरुषस्य त्रीण्यपि रूपाणि उक्तानि, प्रथम पुरुषस्य त्रीण्यपि रूपाणि उक्तानि। इदानीं मध्यम पुरुषे एकवचने शिपि सिपः स्थाने थलि ऊर्नु थ थस्य इडागमे अयं धातुः तु अनेकाच वर्तते, अतः सेट् वर्तते। अनेकाच धातवः अनिटो न भवन्ति, एकाचः एव धातवः भवन्ति। ऊदृढि दन्तैर् यौति रूक्ष्णु शिङ् स्नु नुक्चु श्वीडिङ् श्रीबि ब्रिङ् ब्रिङ् भ्यां च विनै काचो एकाचः अजन्तेषु निहताः स्मृताः। एकाचः निहताः स्मृताः, अयं धातुः अनेकाच अस्ति, अतः अयं शेट वर्तते। स्थलः इडागमे ऊर्णु इथ नु शब्दस्य द्वित्वे ऊर्णु नु इथ। अत्र थल् पित् वर्तते, पित्वात् तस्मिन् परे धातोः उकारस्य गुणः प्राप्तः अस्ति, सार्वधातुकार्धातुकयोः इति। तं प्राप्तं गुणं बाधित्वा किं क्रियते? विभाषोर्णोः इति सूत्रेण विकल्पेन निद्बद् भावो विधीयते। सूत्रस्य अर्थः अस्ति इडादि प्रत्ययो वा ङित् स्यात्। बीज इट् इति सूत्रात् इट् इति पदम् अनुवर्तते।
इट इत्यस्य अर्थः इडादि प्रत्ययः लक्षणया ङित् इति पदं गाङ्कुटादिभ्यो युनिन् ङित् इति सूत्रात् अनुवृत्तं विभाषा इति पदं सूत्रे वर्तते एव। अतः ऊर्णोः अर्थात् ऊर्णुधातोः परः यः इडादि प्रत्ययः सः विकल्पेन ङिद्वत् भवति। तो इडादि प्रत्ययः अस्ति इथ, सः इथ प्रत्ययः यद्यपि पित् वर्तते, नापि कित् नापि ङित्, परन्तु अनेन सूत्रेण इडादित्वात् विकल्पेन ङित्वं विधीयते। ङित्वपक्षे किङिति च इति गुणनिषेधो भविष्यति, गुणनिषेधे उभङ्गादेशो भविष्यति, उभङ्गादेशे कृते ऊर्णु नुबिथ इति रूपं। ङित्वं विकल्पेन अस्ति, ङित्वा भावपक्षे गुणो भविष्यति, उकारस्य गुणे ओकारे अवादेशे ऊर्णु नबिथ एवं च थलि रूपद्वयं जातम्, ऊर्णु नुबिथ ऊर्णु नबिथ। अग्रे ऊर्णु नुबथुः, ऊर्णु नुव, ऊर्णु नाव, ऊर्णु नव, ऊर्णु नुबिब, ऊर्णु नुबिम। एवं च परस्मैपदे रूपाणि उक्तानि आत्मनेपदे ऊर्णु नुवे, ऊर्णु नुवाते, ऊर्णु नुबिरे, ऊर्णु नुबिषे, ऊर्णु नुबाथे, ऊर्णु नुबिध्वे, ऊर्णु नुबिध्वे, ऊर्णु नुवे, ऊर्णु नुबिबहे, ऊर्णु नुबिमहे। एवं आत्मनेपदे अपि रूपाणि उक्तानि, एवं प्रकारेण लिट् लकारस्य रूपाणि उक्तानि। अग्रे लोट् लकारम् आरभ्य रूपाणि वक्ष्यन्ते। भवतु अत्र पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।